नमो नमः भद्रं कर्णे विष्णुदेवाः भद्रं पश्येमाक्षभिर्यजत्राः श्रीगङ्गैर्यजत्रां स्वस्तनोभिः विषयमदेवहिदयदाः स्वस्य नस्तारुष्टनेः स्वस्य नो बृहस्पतिर्दधातु तयानस्तनुभासं च मया गिरिसञ्चवोचदधिवक्ता पृथमोदेवजाधिक अरुण उत भभ्रस्तु मंगलः जे क्षेमागो रुद्र परिजय धन्वनो हेतिरस्मान्नक्तु विश्वदः अथो यविजुधिस्तवारे अस्मन्निधे हितौ नमस्ते अस्तु भगवन् विश्वेश्वराय महाजन्मः नमो हिरण्यवाहवे सेनान्यैशाञ्चपतये नमो नमो विश्वेश्वरापतये नमो नमो वञ्चते वञ्चते स्थायूनां पतये संकीर्तलोहिता येषां पुरुषाणामेषां स्तन्न निवर्तन्यत्य जगन्ते अन्यद् रूपे अहनीत्योर्वाची समः नादित्यकाश्यपि भागोऽस्ति घोषणोत्यलकघोषणोति प्रवेद सुहृतस्य